नमः सर्वेभ्यः। अद्य लीलावती कक्षायां सर्वेषां स्वागतम्। वयं प्रार्थनया आरम्भं कुर्मः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। अत्र एकनिमिषं, प्रथमं तावत् भारतीयगणितशास्त्रविषये बहवः विषयाः, अज्ञातविषयाः सन्ति। इदं ज्ञातव्यं यत् वयम् अत्र केवलम् एकस्याः ग्रन्थ लीलावत्याः अध्ययनं कुर्मः, ग्रन्थस्य अध्ययनं कुर्मः। एतस्याः पूर्वम् अथवा एतस्य ग्रन्थस्य पूर्वमपि बहवः ग्रन्थाः आसन्, अनन्तरमपि बहवः ग्रन्थाः आगताः, किन्तु परम्परायां कथम् अस्य ग्रन्थस्य स्थानं विद्यते इत्येतेषु विषयेषु वयम् अग्रे पश्यामः। एकनिमिषम्। सर्वे द्रष्टुं शक्नुवन्ति वा इदानीम्? आम् शक्नोमि। उत्तमम्, भवतु। अतः लीलावती ग्रन्थस्य अध्ययनं कुर्मः इति धिया अत्र सर्वे समागताः। वयं लीलावती ग्रन्थस्य परिचयं प्रथमं प्राप्नुमः, अनन्तरं तस्य अध्ययनमपि कुर्मः। किन्तु भारतगणितशास्त्रपरम्परायां नैके ग्रन्थाः विद्यन्ते, तेषां परिचयः इत्यादिकं वयम् अग्रे पश्यामः। अतः कान् विषयान् अग्रे पश्यामः, कान् विषयान् इदानीं पश्यामः इति प्रथमम् अहं वक्तुम् इच्छामि। अग्रे गच्छतु। कालान्तरे द्रष्टव्याः विषयाः इति प्रथमम् अहम् अत्र उपस्थापयामि। भारतीयगणितशास्त्रस्य इतिहासः, इतिहासः नाम वेदकालादारभ्य अद्यावधि अद्यपर्यन्तं भिन्नभिन्न गणितज्ञाः आसन्, खगोलज्ञाः आसन्, अन्यवैज्ञानिकाः आसन्, तेषां परिचयः, तेषां कृतीनां परिचयः, तत्सर्वम् अग्रे अनन्तरं लीलावत्यनन्तरं द्रष्टुं शक्यते। यतोहि पारिभाषिकशब्दबाहुल्यात् इदानीम् अहं तस्य उपस्थापनं करोमि चेत् किञ्चित् कठिनता प्रायः स्यात्। अनन्तरम् आधुनिकगणितसिद्धान्तात् अस्माकं गणितसिद्धान्तं कथं भिद्यते इति, इदानीं वयं पाश्चात्यपद्धतिम् अनुसृत्य कुर्वन्तः स्मः गणितं अस्माकं विद्यालयेषु, पाठशालासु च ये छात्राः सन्ति ते सर्वे, वयमपि यदा पठितवन्तः तदानीम् अस्माकं शिक्षणसमये वयम् आधुनिकपद्धतिम् अनुसृत्य एव पठितवन्तः। किन्तु काचन पद्धतिः आसीत् पूर्वम्, अनन्तरं केचन भेदाः आसन् सिद्धान्तेषु, कथं गणितं करणीयम् अथवा गणितस्य प्रक्रिया कीदृशी स्यात्, कीदृशप्रमाणानि स्वीकर्तव्यानि इत्यादिविषयेषु मतभेदः अस्ति आधुनिक गणितस्य अस्माकं गणितस्य उभयोः मध्ये। तादृशभेदः कः, तस्य प्रयोजनं किम्, तस्मात् लाभं प्राप्तुं शक्यते वा इत्यादिविषयेषु अपि अनन्तरं पश्यामः। लीलावती ग्रन्थः संस्कृतेन अस्ति इति कारणात् श्लोकरूपेण निबद्धा, कदाचित् सूत्ररूपेण मध्ये मध्ये विषयाः उपस्थापिताः, तस्मात् लीलावत्याः काव्यसौन्दर्यम् अपि विद्यते। एतत् केवलं नीरसग्रन्थः इति वक्तुं न शक्यते। गणितशास्त्रप्रतिपादनं करोति अयं ग्रन्थः इति कारणात्
नीरसः भवितव्यः इति न. ग्रन्थस्य अस्य काव्यसौन्दर्यम् अतीव श्रेष्ठतरं वर्तते इति विदुषां मतम्. अतः सौन्दर्यविषये अपि अनन्तरं पश्यामः, यतोहि प्रथमतया ग्रन्थाध्ययनं करणीयम्. अनन्तरं छन्दसः विचारः, श्लोकरूपेण बहुधा बहुत्र निबध्यते इति कारणात् तेषां छन्दः किं, प्रत्येकस्य श्लोकस्य छन्दः किम् इति इत्यस्मिन् विषये अपि गहनविषये गहनविचाराः अनन्तरम् उपस्थाप्यन्ते. इदानीं केवलं कस्यचन श्लोकस्य छन्दः किम् इति एव तावदेव पश्यामः. अनन्तरं भूतसङ्ख्या कटपयादिसङ्ख्या इत्यादिविषयेषु अपि अध्ययनं करणीयम्. सामान्यतया अधुना वयं चिह्नरूपेण एकं द्वे त्रीणि चत्वारि इति नव अनन्तरं शून्यस्य अपि एकं चिह्नम् अस्ति. तादृशचिह्नम् अथवा अङ्कम् इति उच्यते. अङ्कान् दश अङ्कान् उपयुज्य एव वयं सङ्ख्यायाः प्रतिपादनं प्रदर्शनं सर्वं कुर्वन्तः स्मः. किन्तु संस्कृते अत्युत्तम अतिसौन्दर्ययुतप्रदर्शनप्रक्रिया एका अस्ति, तस्याः नाम भूतसङ्ख्या इति. कटपयादिसङ्ख्या अपि अतीव सरसा अस्ति. एते के इति अनन्तरं वयं पश्यामः. अग्रे गच्छतु. ये पूर्वोक्ताः अंशाः अनन्तरमेव द्रष्टव्याः, यतोहि किञ्चित् वा ग्रन्थस्य परिचयः ग्रन्थस्थ अंशानां परिचयः भवेत् प्रथमम्, अन्यथा कठिनता भवति इति कारणात् अनन्तरं पश्यामः इति मया उक्तम्. इदानीं सद्यः द्रष्टव्याः, इदानीमेव आरम्भे एव द्रष्टव्याः विषयाः अपि सन्ति, ते के इति. प्रथमं संवत्सरेषु सम्बन्धः. संवत्सर वयं भिन्नभिन्नसंवत्सराणां सङ्ख्या सङ्ख्यानाम् उपयोगमपि कुर्वन्तः स्मः. उदाहरणं शालिवाहनवर्षः इति, अथवा इदानीं क्रिस्तववर्ष 2016 यत् इति यदुच्यते तदस्माकं सामान्यपरिचये तु अस्ति. किन्तु भारते पारम्परिकरीत्या विक्रमसंवत् इति, शालिवाहनशक इत्यपि मुख्यतया पद्धतिद्वयम् अस्ति. तत् किम् इति पश्यामः. अनन्तरं भास्कराचार्यस्य देशकालकृतिविचारः. भास्कराचार्यः एव लीलावतीग्रन्थस्य कर्ता, प्रणेता. अतः तस्य देशः, प्रदेशः कुत्र अस्ति, कालः कदा, अनन्तरं एका एव कृतिः वा अथवा तदतिरिच्य अपि कृतयः सन्ति वा इत्यस्मिन् विषये अपि किञ्चित् द्रष्टव्यम्. अनन्तरं लीलावती, साक्षात् अस्माभिः स्वीकृतः ग्रन्थः लीलावती अस्ति. लीलावतीविषये संक्षिप्तपरिचयं प्राप्नुमः. अनन्तरं साक्षात् ग्रन्थे प्रविशामः. अग्रे गच्छतु. प्रथमं तावत् संवत्सरेषु सम्बन्धः इति. क्रैस्तवसंवत् इति अत्र यद् मया प्रदर्शितं तद् किम् इति वदामि. यद् इदानीम् अधुना 2016 इति यदुच्यते, षोडशाधिकद्विसहस्रवर्षम् इति यदुच्यते, तदेव क्रैस्तवसंवत् इति अहं वदामि, वक्तुम् इच्छामि. यद्यपि क्रैस्तव इति नाम सर्वैः न अङ्गीक्रियते, किन्तु सौकर्यार्थम् अहं तथा इदानीं वदामि. अग्रे अन्यनामानि अपि उपयोक्तुं शक्यते. तत्र अस्माकं परम्परायाम् अन्यसंवत्सरगणनाः अपि सन्ति. एका मुख्या प्रक्रिया अस्ति विक्रमसंवत् इति. विक्रमादित्यस्य राज्याभिषेकः यदा जातः तदा प्रभृति अयं कालगणना अथवा इयं कालगणना प्रचलन्ती अस्ति. तत्र कः सम्बन्धः इत्युक्ते, अष्टपञ्चाशत् यदा अष्टपञ्चाशत्तमवर्षः आसीत् विक्रमसंवत् प्रक्रियायां, तदानीमेव क्रैस्तवसंवत्सरक्रमः आरब्धः. साक्षात् तथा नास्ति. क्रैस्तवसंवत्सरः इण्टर्पोलेट् एक्स्ट्रापोलेटेड् इति वक्तुं शक्नुमः. यदा सः आसीत् तदानीमेव आरब्धः अयं क्रमः इत्यादि न. अनन्तरकालीनः कश्चन आगत्य पूर्वम् एवं स्यात् इति तस्य पूर्वम् अतिदेशं कृतवान् इति कारणात् तथा भवतु. किन्तु एवमेव अस्माकं
गणना इदानीन्तनदिनेषु भवति. अनन्तरं नवसप्ततितमक्रैस्तवसंवत्सरे इत्युक्ते यदा क्रिस्तुसंवत्सरः आरब्धः तदानीं नवसप्ततितमवर्षे एव शालिवाहन इति कश्चन राजा आसीत्. शालिवाहनराजा राज्ञः अथवा शालिवाहनराजा इति वक्तुं शक्यते. शालिवाहनराजस्य राज्यम् अथवा शासनम् आरब्धम्. अतः तस्य नाम्नि एव अन्यकालगणना एका आरब्धा इति एवं सम्बन्धः अस्ति. उदाहरणरूपेण वक्तव्यं चेत् इदं वर्षम् अस्ति षोडशोत्तरद्विसहस्रक्रैस्तवसंवत् इति. समानवर्षस्य सूचना विक्रमसंवत्क्रमेण कर्तव्यं, सूचना दातव्या इति चेत् एवं भवति. द्विसप्तत्युत्तरद्विसहस्र 2072 विक्रमसंवत् भवति. समान आङ्ग्लवर्षम् अथवा आङ्ग्लसंवत् इत्येव अपि इदानीं व्यवह्रियते. इदानीं शालिवाहनशकवर्षे कथं वक्तुं शक्नुमः 2016 इत्युक्ते एवं वक्तुं शक्नुमः अष्टात्रिंशदुत्तरनवदशशत 1938 शालिवाहनशकवर्षम् इति वक्तुं शक्यते. समान आङ्ग्लवर्षमेव किन्तु विक्रमसंवत् क्रमेण सङ्ख्या अधिका भवति यतोहि विक्रमसंवत् पूर्वमेव आरब्धा. शालिवाहनशकवर्षप्रक्रिया तु अनन्तरम् आरब्धा इति कारणात् तत्र सङ्ख्या न्यूना भवति आङ्ग्लवर्ष अपेक्षया. एतद् किञ्चित् सम्यक्तया अवगन्तव्यं यतोहि अस्माकं ग्रन्थेषु बहुत्र शालिवाहनवर्षस्य अथवा विक्रमसंवत् विषय उपस्थापनमेव भवति. तयोः मध्ये अथवा तेषां मध्ये कः सम्बन्धः इति सम्यक् स्पष्टतया ज्ञातव्यम् अस्माभिः. श्रूयतां वा कोऽपि? हा क्षम्यताम्. एकनिमिषं, क्लेशः जातः मध्ये. एकनिमिषम्. इदानीं द्रष्टुं शक्यते वा सर्वैः? हरि ओम्. अस्तु, धन्यवादः. हा अग्रे लीलावती गणितग्रन्थस्य कः रचयिता इति चेत् भास्कराचार्यः. भास्कराचार्यस्य विषये किञ्चित् परिचयं प्राप्नुमः. प्रथमं भास्कराचार्यः कः? सः तु प्रसिद्धगणितज्ञः, खगोलशास्त्रकारः इत्यादि तु प्रसिद्धविषयः वयमपि जानीमः. किन्तु किञ्चित् अन्य विवरणानि अपि प्राप्नुमः इदानीं. तस्य कालः कदा इति चेत् शालिवाहनशकविषये एवं भवति 1036-1107 इति उच्यते. तदेव अग्रे अपि आङ्ग्लसंवत्सरक्रमे अपि लिख्यते तत्र. अतः प्रायः इतः नवशतवर्षेभ्यः प्राक् तस्य जन्म अभवत्. वस्तुतः अग्रे गतवर्षे एव तस्य नवशततमजन्मवर्षम् इति ते आचरितवन्तः. तदानीं देशे बहुत्र तस्य ग्रन्थस्य अध्ययनं, लीलावत्याः अध्ययनं, बीजगणितस्य अध्ययनम् इत्यादीनाम् अध्ययनं तु जातम् इति प्रसिद्धः अस्ति. अनन्तरं तस्य जन्मस्थानं कुत्र चेत् विज्जलविड इति केचन वदन्ति. अधुना बीजपुरः इति, बीजापुर् इति यदुच्यते कर्णाटकराज्ये तत्र एव इति. किन्तु केचन अन्यत्र कुत्रापि आसीत् महाराष्ट्रे इत्यपि वदन्ति. किन्तु विज्जलविड इति एकस्मिन् स्थाने एव तस्य जन्म अभवत् इति. कदाचित् उत्तरकर्णाटके अथवा दक्षिणमहाराष्ट्रे इति वक्तुं शक्यते. तत् स्थानमेव तस्य जन्मस्थानम्.
अनन्तरं तेन रचिताः ग्रन्थाः अथवा रचितौ ग्रन्थौ इत्यपि प्रथमं सिद्धान्तशिरोमणिः इति शकवर्षे द्विसप्तति उत्तरसहस्रवर्षे लिखितवान् इत्यपि सूचना प्राप्यते. सिद्धान्तशिरोमणिः इति मुख्यग्रन्थः, मुख्यतमग्रन्थः अस्ति. तत्र तस्य ग्रन्थे चत्वारः भागाः सन्ति अन्तर्भवन्ति. लीलावती, बीजगणितं, ग्रहगणितं, गोलाध्याय अध्यायः इति. लीलावती कश्चन पृथक् ग्रन्थः नास्ति वस्तुतः. सिद्धान्तशिरोमणिग्रन्थे कश्चन भागः एव लीलावती इति परिगण्यते. अनन्तरं बीजगणितम् इति द्वितीयभागः अस्ति, ग्रहगणितम् इति तृतीयभागः, गोलाध्यायः तृतीयचतुर्थभागयोः विषयः कः इति चेत् खगोलशास्त्रसम्बद्धविषयः तत्र प्रतिपादितः. अनन्तरम् अन्यग्रन्थः अपि कश्चन विरचितः भास्कराचार्येण, करणकुतूहलम् इति तस्य ग्रन्थस्य नाम. इदानीमपि लभ्यते, व्याख्यानसहितमपि लभ्यते चौखम्बातः. खगोलशास्त्रसम्बद्धः ग्रन्थः अस्ति. तत्तु तेन वृद्धावस्थायां लिखितम् इदं पुस्तकम् अथवा अयं ग्रन्थः लिखितः तेन इति अस्ति. इदानीं स्थूलतया लीलावती बीजगणितयोः भेदः कः इति वक्तव्यम्. लीलावती व्यक्तगणितम् इति उच्यते, बीजगणितम् अव्यक्तगणितम् इति. सङ्ख्यानाम् उपयोगं कृत्वा साक्षात् सङ्कलनं, व्यवकलनम्, अडिशन् सब्ट्राक्षन् इत्यादि सङ्कलनं, व्यवकलनम् इत्यादि उपयुज्य वयं किमपि व्यवहारं कुर्मः. तत्र व्यक्तगणितम् इति उच्यते. अव्यक्तगणितं नाम भिन्नभिन्नविषयाः सन्ति किन्तु एकस्य पदार्थस्य ज्ञानं नास्ति. सः पदार्थः कः इति अस्माभिः ज्ञातव्यः, अतः सः अस्माभिः अन्वेष्टव्यः एकया प्रक्रियया इति. तादृशगणितस्य नाम अव्यक्तगणितम् इति. अस्तु, कालान्तरे व्यक्त अव्यक्तगणितयोः मध्ये इतोपि कः भेदः इत्यादि विषयेषु स्पष्टता जायते एव. आनन्द, चित्रं किञ्चित् बृहत् कर्तुं शक्नोति वा? हा, एकनिमिषं. गुरुप्रसादः किञ्चित् बृहत् करोति वा? तत्र प्रथमं शो पार्टिसिपेण्ट्स् इति तदेकवारं क्लिक् करोतु. अस्तु, अनन्तरं चाट् क्लोस् करोतु. अत्र म्यूट् वामतः अस्ति बटन्. म्यूट् वामतः. मया किं करणीयं? भवता एव. तत् म्यूट् वामतः कश्चन बटन् अस्ति, म्यूट् अण्ड् म्यूट् जानाति खलु? अस्तु अस्तु, तत् क्लिक् करोतु. अनन्तरं चाट् क्लोस् करोतु. दक्षिणतः उपरि चाट् इति किमपि इदानीं नास्ति. अस्तु अस्तु, तत् क्लोस् करोतु. इदानीं प्रायः बृहत् अस्ति. तत्र प्रथमम् अस्तु. इदानीं कथमस्ति केशव? सम्यक् अस्ति. इदानीं तु तथैव अस्ति वा? पूर्ववदेव तथैव अस्ति, तथैव अस्ति. मध्ये किञ्चित् बृहत् अस्ति. इदानीं सम्यक् अस्ति. एवं कुर्मः, चिन्ता मास्तु. अतः अस्तु अस्तु, अनुवर्तयामः. सिद्धान्तशिरोमणिः इति अनन्तरं या सञ्चिका अत्र प्रदर्श्यते अनन्तरमपि वयं प्रेषयामः अथवा कुत्रचित् स्थापयामः. अतः अनन्तरं पठितुमपि सर्वे शक्नुवन्ति. मूलग्रन्थौ द्वौ, मुख्यग्रन्थौ द्वौ इति भास्कराचार्येण विरचितौ ग्रन्थौ. सिद्धान्तशिरोमणिः इति एकः, करणकुतूहलम् इति एकः द्वितीयः. सिद्धान्तशिरोमण्याः कश्चन भागः एव लीलावती इति. अस्तु, एतद्द्वयमपि मुख्यम्. अनन्तरम् अन्ये केचन वदन्ति भास्करव्यवहारः, विवाहपटलः इति द्वौ ग्रन्थौ अपि भास्कराचार्येण विरचितौ इति. अत्र तु प्रमाणं नास्ति इति केचन वदन्ति. प्रामाणिकग्रन्थौ एव
इति अन्ये वदति अतः तत्र इदानीमपि चर्चा प्रचलति अग्रे गच्छतु लीलावती ग्रन्थे के के विषयाः प्रतिपादिताः इति अत्र तु प्रायः न सम्यक् पूर्णम् अवगन्तुं शक्यते किन्तु एवं विषयाः सन्ति इति अहं प्रदर्शयामि अनन्तरं मध्यमिति किञ्चित् वदामि आङ्ग्लेन प्रथमं तु मङ्गलश्लोकः अस्ति परिभाषाः सन्ति परिभाषाः नाम मुख्य टेक्निकल् टर्म्स् अनन्तरं स्तुतिः सङ्कलितव्यवकलित इत्युक्ते अडिशन् सब्ट्राक्षन् अनन्तरं गुणनप्रकारः गुणन इत्युक्ते मल्टिप्लिकेशन् इत्यादि भागहारः डिविशन् वर्ग स्क्वयर् वर्गमूल स्क्वयर् रूट् घन घनमूल घन क्यूब् अस्ति घनमूलं क्यूब् रूट् अतः अनन्तरं शून्य एवमेव अन्ये विषयाः सन्ति शून्यपरिकर्माष्टकम् इत्युक्ते शून्यम् इति सङ्ख्या अस्ति शून्यम् इति सङ्ख्याम् उपयुज्य भिन्नभिन्न कर्माणि अथवा सङ्कलनं व्यवकलनं सर्वं कर्तुं शक्यते इति इत्यस्मिन् विषये सः प्रतिपादयति अनन्तरम् अन्यविषयाः त्रैराशिकं मिश्रव्यवहारः श्रेढी क्षेत्रव्यवहारः कुट्टक इत्यादि विषयाः सन्ति ते के इति कालान्तरे वयं साक्षात् तत्रैव गत्वा पठामः इदानीं विवरणेन किमपि तावत् प्रयोजनं न भवति अग्रे लीलावती इति ग्रन्थः स्वीकृतः अस्माभिः अध्ययनार्थम् अतः लीलावती इति कथं नामकरणं जातं नाम नाम्नः कारणं किम् इति प्रथमं तावत् पश्यामः लीलावती इति अस्ति लीला मतुप् इति तद्धितप्रत्ययं योजयामः चेत् लीलावत् इति आगच्छति तत्रैव स्त्रीलिङ्गे अथवा स्त्रीप्रत्यययोजनेन लीलावती लीलावान् इति आगच्छति प्रायः पुल्लिङ्गे लीलावती इति स्त्रीलिङ्गे आगच्छति अतः मतुप् अस्याः अथवा अस्यां वा अस्ति इति अर्थे मतुप् इति तद्धितप्रत्ययः उपयुज्यते तत्र अस्तु प्रथमं लीला इत्यस्य पदस्य कोऽर्थः इति चेत् केलिः विलासः क्रीडा क्रीडा इति मया अत्र न साक्षात् स्थापितं किन्तु क्रीडा इत्यपि अर्थः अस्ति आङ्ग्लेन स्पोर्ट् इति उच्यते स्पोर्ट् नाम साक्षात् यद् कन्दुकक्रीडा इत्यादि न सामान्यतया केलिः इति उच्यते विनोदार्थं क्रियते अथवा विलासः इत्यादि शृङ्गारभावचेष्टा शृङ्गाररसः इति यद् रतः कश्चन प्रियः अस्ति प्रिया अस्ति तयोः मध्ये शृङ्गारभावः यः अस्ति तेन भावेन या चेष्टा क्रियते तादृशी चेष्टा अपि लीला इति उच्यते लीलावती इत्युक्ते लीला यस्याः अस्ति सा लीलावती अत्र लालित्यं रमणीयत्वं क्षम्यताम् अत्र मुद्रणदोषः अस्ति रमणीयत्वम् इति भवेत् एकनिमिषम् किमपि दृश्यते वा इदानीं न ब्लाङ्क् स्क्रीन् एव एकनिमिषम् हरि ओं गुरुप्रसाद आगतवान् क्षम्यताम् उच्यते अभवत् किं करणीयं करोतु एकनिमिषम् शब्दः सम्यक् न श्रूयते केवलं करोतु
मम स्क्रीन् दृश्यते खलु न इदानीं सम्यक् अस्ति द्रष्टुं शक्नुवन्ति वा सर्वे अतः लीलावती इति ग्रन्थस्य नाम लालित्यम् अथवा ब्यूटी इत्यादि वयं वदामः तद् अस्ति रमणीयत्वं रमणीयत्वम् इति भवेत् तत्र मुद्रणदोषः अस्ति रमणीयत्वम् अपि अस्ति ग्रन्थे इति लीलावती किन्तु कदाचित् वयं शृणुमः यत् लीलावती भास्कराचार्यस्य पुत्री आसीत् अथवा कदाचित् पत्नी इत्यपि केचन वदन्ति तादृशेषु विषयेषु तु केवलं कथाः एव श्रूयन्ते इति कारणात् अहं तत्र न गच्छामि इदानीं साक्षात् ग्रन्थात् सः किं वक्तुम् इच्छति किमर्थं लीलावती इति नामकरणं तेन कृतम् इत्यस्मिन् विषये एव अहं वदन् अस्मि अतः लीला अस्याः अस्ति कस्याः अस्ति इति चेत् पाटीगणितस्य इति उच्यते पाटी इति एकं संस्कृतपदं पाटी इति दीर्घ ईकारान्तपदं तत्र पाटी इत्युक्ते प्रक्रिया इति अर्थः अतः गणितप्रक्रियाम् एव वदति अस्मिन् ग्रन्थे अतः लीलावती पाटी इत्येव अयं ग्रन्थस्य अस्य ग्रन्थस्य नाम वस्तुतः अतः एकां प्रक्रियां वदति भास्कराचार्यः कीदृशी प्रक्रिया इत्युक्ते लीलावती प्रक्रिया प्रक्रिया लीलावती वा अथवा प्रक्रियायाः प्रदर्शनं लीलावत् अस्ति वा इति चेत् द्वयमपि अस्ति अतः लीलावती इति ग्रन्थस्य नामकरणे मुख्योद्देशः इदमेव अस्ति अनन्तरम् अत्र एकः विद्वान् एवम् अवदत् इति अहं तत्र तस्य वचनमपि स्थापितवान् भास्कराचार्यस्य पद्यानि प्रक्रियां विवृण्वन्ति प्रक्रिया नाम काचन पद्धतिः प्रथमम् एवं करणीयं द्वितीयम् एवं करणीयं तृतीयम् एवं करणीयम् एवं कुर्वन्तः भवामः चेत् अग्रे फलितांशः आगच्छति इति विविधाः प्रक्रियाः सन्ति तादृश्यः प्रक्रियाः एव उच्यन्ते अस्मिन् ग्रन्थे अतः तत्र विद्यमानानि पद्यानि किं वदन्ति प्रक्रियां वदन्ति अथवा विवृण्वन्ति अथवा उदाहरणरूपेण दृश्यन्ते अत्र विषयद्वयमस्ति लीलावतीग्रन्थे प्रथमविषयः एका गणना कथं कर्तव्या कीदृशी प्रक्रिया अनुसर्तव्या इति प्रथमं वदति अनन्तरम् उदाहरणरूपेण सः एकनिमिषम् उदाहरणरूपेण सः अन्य उदाहरणानि ददाति इत्युक्ते पूर्वोक्त प्रक्रियया एका गणना कथं कर्तव्या तन्निमित्तम् एकम् उदाहरणम् इदानीम् अहं ददामि इति उदाहरणानि अपि मध्ये मध्ये उदाहरणानि ददाति अतः प्रक्रियाः सन्ति उदाहरणानि सन्ति ग्रन्थेऽस्मिन् उभयत्र अपि वयं पश्यामः चेत् उदाहरणरूपेण ये श्लोकाः सन्ति तत्रापि प्रक्रियारूपेण ये श्लोकाः सन्ति तत्रापि वयं पश्यामः यत्र कुत्रापि वयं पश्यामः तत्र अनुपमं लालित्यं वर्तते अतीव उत्तमपदप्रयोगः अस्ति उचितपदप्रयोगः रमणीयपदप्रयोगः अस्ति एतस्मात् कारणात् लीलावती इति कस्याश्चन स्त्रियः नाम अस्ति तस्य पुत्र्याः नाम अस्ति पत्न्याः नाम अस्ति इति स्वीकर्तुम् इच्छा नास्ति चेदपि चिन्ता नास्ति ग्रन्थस्य लालित्यात् रमणीयत्वादेव लीलावती इति वयं ग्रन्थस्य नाम स्वीकर्तुं शक्नुमः अग्रे गच्छतु पूर्वं किम् उक्तम् लीलावतीग्रन्थे कीदृशप्रक्रियाः सन्ति कीदृशप्रक्रियाः सन्ति इति विशदतया नोक्तं मया किन्तु तथापि केचन अंशाः सन्ति घनवर्गशून्यविषये व्यवहारः कुट्टक इत्यादि व्यवहारः सन्ति तत्र इति मया उक्तम्
अनन्तरं लीलावती इति ग्रन्थस्य नामकरणं किमर्थं तथा अभवत् इति मया उक्तम्। इदानीं लीलावती ग्रन्थस्य व्याख्यानानि बहूनि सन्ति, प्रायः 30+ व्याख्यानानि सन्ति इति श्रूयते, किन्तु मुख्यतया 12 व्याख्यानानां नाम अत्र नामानि प्रदर्शितानि मया। कानिचन उदाहरणानि अहम् इतः एव पठामि। गणितामृतलहरी, पाटीगणितकौमुदी, गणितामृतसागरी इत्यादि व्याख्यानानि सन्ति। अत्र पश्यतु तेषां कालः कदा इति, प्रायः 800 वर्षेभ्यः पूर्वं, 700-500 वर्षेभ्यः पूर्वम् इति अविच्छिन्नतया सा परम्परा आसीत्। यदा सः लीलावत्याः रचनां कृतवान् तदा प्रभृति अद्यावधि एतस्य ग्रन्थस्य अध्ययनं बहुभिः क्रियते एव। अतः अनन्तरं यदा समयः अस्ति एतेषां नामानि कानि इत्यादि विषयेषु इतोपि द्रष्टुं वयं शक्नुमः, भवन्तः अपि शक्नुवन्ति। अग्रे गच्छतु। अतः भास्कराचार्यस्य विषये केचन विवर केचन विषयाः दृष्टाः, अनन्तरं लीलावती नामनः कारणम्, अनन्तरं तत्र के विषयाः स्थूलतया प्रतिपादिताः इत्यस्मिन् विषये अपि अधीतम्। इदानीं साक्षात् लीलावती ग्रन्थं प्रविशामः। तत्र मङ्गलश्लोकेन ग्रन्थारम्भः अस्ति। प्रथमं तावत् श्लोकं पठामि, अनन्तरं तस्य विवरणमपि दीयते। प्रीतिं भक्तजनस्य यः जनयते, विघ्नं विनिघ्नन् स्मृतः, तं वृन्दारकवृन्दवन्दितपदं नत्वा मतङ्गाननं, पाटीं सद्गणितस्य वच्मि चतुरप्रीतिप्रदां प्रस्फुटां, संक्षिप्त अक्षरकोमलामलपदैः लालित्यलीलावतीम् इति। प्रथममङ्गलश्लोके एव लालित्यलीलावतीम् इति लीलावतीशब्दः आगच्छति। अयं श्लोकः गजाननस्य विषये मङ्गलश्लोकत्वेन क्रियते भास्कराचार्येण। इदानीम् अन्वयः। यः स्मृतः भक्तजनस्य विघ्नं विनिघ्नन् प्रीतिं जनयते, तं वृन्दारकवृन्दवन्दितपदं मतङ्गाननं नत्वा चतुरप्रीतिप्रदां प्रस्फुटां संक्षिप्ताक्षरकोमलामलपदैः लालित्यलीलावतीं सद्गणितस्य पाटीं वच्मि इति वदति सः। इत्युक्ते स्थूलतया किं, गजाननस्य नमनं करोति प्रथमम्, अनन्तरं सद्गणितस्य पाटीं वदति। पाटी इत्युक्ते प्रक्रिया इति पूर्वमपि उक्तम्, अतः पाटीं वच्मि इत्युक्ते प्रक्रियां वदामि इति। अग्रे गच्छतु। अत्र प्रथमं कठिनपदार्थाः के के सन्ति इति पश्यामः, अनन्तरं साक्षात् आहत्य कः विषयः इति। वृन्दारकवृन्दवन्दितपदः इति एकं पदं गजाननस्य विशेषणं, वृन्दारकानां वृन्दैः वन्दितं पदं यस्य सः इति। अत्र सर्वं स्पष्टीकरणार्थम् अहं तत्रैव प्रदर्शितवान्, अतः सर्वे अत्र द्रष्टुं शक्नुवन्ति। वृन्दारकाः देवाः, वृन्दम् इत्युक्ते समूहः, पदं पादः, अतः देवसमूहेन वन्दितं पादं यस्य सः, देवाः तं वन्दन्ते इत्येव अर्थः तावदेव। मतङ्गाननः मतङ्गस्य आननम् इव आननं यस्य, मतङ्गः इत्युक्ते गजः, गजाननः इत्येव अर्थः। अनन्तरं चतुरप्रीतिप्रदा, प्रीतिं प्रददाति इति प्रीतिप्रदा। चतुराणाम् अथवा चतुरेभ्यः, चतुराणाम् इत्युक्ते ग्रहणधारणपटुः इति तर्कशास्त्रव्याख्यानेषु उच्यते। ग्रहणशक्तिः अपि अस्ति तस्य, धारणशक्तिः अपि अस्ति तस्य, अतीव प्रतिभाशाली स्यात्। तथादृशचतुराणां चतुरेभ्यः प्रीतिप्रदा इत्युक्ते प्रीतिं ददाति इति चतुरप्रीतिप्रदा। अनन्तरं
स्फुटा प्रस्फुट प्रस्फुट इत्युक्ते सुस्पष्ट अतीव जटिल पदैः नोक्ता सरल पदैः एव उक्ता स्पष्टतया विषय प्रतिपादनम् एव मुख्य अंशत्वेन स्वीकृतम् अनन्तरं संक्षिप्ताक्षर कोमलामल पदानि संक्षिप्तम् अक्षरं संक्षिप्ताक्षरं संक्षिप्तम् अक्षरम् इत्युक्ते किम् बहुभिः पदैः बहुभिः अक्षरैः वदामः चेत् बहु क्लेशः भवति तथा न वदति यावद् आवश्यकता अस्ति तावदेव स्वीकृत्य वदति सामान्यतया वयं सूत्रविषये वदामः अल्पाक्षरम् असन्दिग्धम् इति एकं सूत्रमस्ति इति चेत् सूत्रस्य लक्षणं किम् इति षड् लक्षणानि उच्यन्ते तत्र अल्पाक्षरम् इति एकं प्रथमं लक्षणम् उच्यते नाम अनावश्यक अक्षराणि तत्र न भवितव्यानि यानि अक्षराणि साक्षात् आवश्यकानि तानि एव सूत्रेषु भवितव्यानि इति अत्र श्लोकेषु अपि तादृश अक्षराणि एव विद्यन्ते इति सः वक्तुम् इच्छति अतः संक्षिप्ताक्षर संक्षिप्तम् अक्षरं संक्षिप्ताक्षरम् अनन्तरं कोमलानि च अमलानि च कोमलम् इत्युक्ते कठिन अतीव कठिनं नास्ति एकैकं पदम् अथवा सर्वे पदानि आहत्य कठिनानि न सन्ति इदानीं कादम्बरी इत्यादि ग्रन्थान् वयं स्वीकुर्मः चेत् साक्षात् पठनवेलायामेव काठिन्यम् अनुभूयते तद्वत् नास्ति कोमलानि पदानि सन्ति इत्युक्ते सरलानि सरसानि इति अमलानि अमलानि इत्युक्ते मलं नास्ति इति अमलं निर्मलम् इत्यादि निर्दुष्टं दोषः नास्ति अधिकसंशोधनं कृत्वा वारं वारं विचिन्त्य एव ग्रन्थः अयं रचितः अस्ति अतः अमलानि पदानि सन्ति अतः कोमलानि च अमलानि च कोमलामलानि संक्षिप्ताक्षराणि च कोमलामलानि संक्षिप्ताक्षरकोमलामलानि संक्षिप्ताक्षरकोमलामलानि पदानि तादृशगुणोपेतपदानि सन्ति अत्र अतः संक्षिप्ताक्षरकोमलामलपदानि तादृशैः पदैः अयं ग्रन्थः विरचितः इति वक्तुम् इच्छति इत्युक्ते ग्रन्थस्य श्रेष्ठत्वं किम् इति वक्तुम् इच्छति तावदेव प्रथमं तावत् देवं स्व इष्टदेवतां नमस्करोति अनन्तरं ग्रन्थस्य विषये ग्रन्थस्य का श्रेष्ठता इति वक्तुम् उपक्रमते तत्र स्पष्टता अस्ति अनन्तरं चतुरेभ्यः प्रीतिं ददाति प्रददाति अनन्तरं संक्षिप्तरूपेण यावदवश्यकता अस्ति तावदेव उक्तं किन्तु कठिनानि अपि न सन्ति कदाचित् अहम् अतीव लघुतमं सूत्रं रचयामि संक्षिप्तरूपेण इति उक्त्वा सूत्रस्य अवगमनमेव दुष्करं भविष्यति अनन्तरं यतोहि तावद् सूक्ष्मतया लिखति अत्र तादृशदोषः अपि नास्ति कोमलानि पदानि एव सन्ति अमलानि पदानि इत्युक्ते अतीव शोधनानन्तरम् अत्यधिकशोधनानन्तरमेव सर्वं प्रतिपादितम् इति निर्दुष्टम् अस्ति इत्यपि अनन्तरं लालित्यलीलावती लालित्येन युक्ता लालित्ययुक्ता लालित्ययुक्ता लीलावती लालित्यलीलावती मध्यमपदलोपसमासः अस्ति लालित्येन युक्ता लालित्यम् इत्युक्ते रमणीयं रमणीयत्वम् इति स्वीकर्तुं शक्यते लालित्ययुक्ता लालित्ययुक्ता लीलावती लीलावती का लीलावती पाटी पाटी प्रक्रिया सा प्रक्रिया एव लीलावती अस्ति लालित्ययुक्ता लीलावती पाटी पाटी इत्युक्ते प्रक्रिया इति अग्रे अपि लिखितवान् अतः तादृशी पाटी लीलावती पाटी अथवा प्रक्रिया अस्ति इति तावद् उक्तम् अग्रे गच्छतु अतः पुनः तदेव सरलार्थाः मया किञ्चित् लिखितः तत्र केचन पदाः तथैव सन्ति किन्तु पश्यामः यः स्मृतः चेत् भक्तानां विघ्नानि नाशयित्वा विनिघ्नन् इति अस्ति विनिघ्नन् इत्युक्ते नाशयति इति अर्थः नाशयित्वा तेषां सुखं जनयति देवसमूहेन वन्दितचरणं वन्दितचरणः सः वन्दितचरणम् इति द्वितीया विभक्तिः
वन्दितचरणं तादृशं गजाननम् अहं नमामि इति भास्कराचार्यः प्रथमं नमस्कारः तस्य नमस्कारः अत्र उक्तः. अनन्तरं ततः चतुराणां प्रीतिदायिकां सुस्पष्टां संक्षिप्ताक्षरकोमलामलपदैः विरचितां लालित्ययुक्तां लीलावतीं सद्गणितस्य प्रक्रियां वदिष्यामि इति. सद्गणितस्य प्रक्रिया, सद्गणितस्य पाठी, पाठी पाठ्याः अथवा प्रक्रियायाः के के विशिष्टगुणाः सन्ति इत्येव पूर्वस्मिन् पत्रे प्रदर्शितमस्ति. अग्रे पूर्वोक्तश्लोकः मङ्गलाचरणम् अथवा मङ्गलश्लोकः इति उच्यते. एकस्य ग्रन्थस्य आरम्भे मङ्गलश्लोकः रचनीयः इति तु सर्वेषां शास्त्रकर्तॄणाम् अभिप्रायः, सर्वेषां शास्त्रपरम्परा काराणाम् अथवा शास्त्रपरम्परायाम् आगतानां तादृशव्यवहारः एव दृश्यते. न्यायशास्त्रेषु अपि एवमेव, यत्र कुत्रापि वेदान्तशास्त्रेषु अपि. न्यायशास्त्रे उदाहरणं निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः इति तर्कसङ्ग्रहग्रन्थस्य आरम्भे मङ्गलश्लोकः अस्ति. तद्वत् अखिलभुवनजन्मस्थेमभङ्गादिलीले विनतविविधभूतव्रातरक्षैकदीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् शेमुषी भक्तिरूपा इति ब्रह्मसूत्रव्याख्यानग्रन्थः श्रीभाष्यम् इति अस्ति, रामानुजाचार्यैः विरचितं भाष्यं. तत्र आदिमश्लोकः मङ्गलश्लोकः यदुक्तं मया सः श्लोकः एव अस्ति. तद्वत् अत्र मङ्गलश्लोकः पूर्वोक्तः श्लोकः एव, किन्तु अत्र अवगन्तव्याः अंशाः केचन सन्ति. ग्रन्थस्य आरम्भे अनुबन्धचतुष्टयम् इति चत्वारः विषयाः सामान्यतया उच्यन्ते, प्रायः कदाचित् व्यक्ततया उच्यन्ते, कदाचित् किञ्चित् संक्षेपरूपेण अथवा तावद्व्यक्ततया न उच्यते, किन्तु भवति एव कदाचित् कथञ्चित् भवति. अनुबन्धचतुष्टयं नाम किम्? ग्रन्थस्य पठने कः अधिकारी अथवा के अधिकारिणः इति वक्तव्यम्. कोऽपि संस्कृतमेव न जानाति, सः अत्र आगन्तुं न प्रभवति अथवा आगत्य अयम् अथवा इमं ग्रन्थं पठितुम् अधिकारी न भवति. अतः अधिकारी कः? अनन्तरं प्रयोजनं किम्? भास्कराचार्यस्य कालात् पूर्वमपि बहवः आसन्, ते अपि गणितपुस्तकानि लिखितवन्तः, किन्तु पृथक्तया इदानीं लीलावती इति ग्रन्थरचना किमर्थम् आवश्यकी इति प्रयोजनं तु वक्तव्यमेव. अनन्तरं सम्बन्धः, यः लिखति सः, अनन्तरं यत् पुस्तकं लिख्यते तत् पुस्तकम्, एतयोर्मध्ये कः सम्बन्धः इति. अनन्तरं यद् पुस्तकमस्ति, यः छात्रः अस्ति, तयोर्मध्ये सम्बन्धः कः इत्यादि विविधसम्बन्धाः सन्ति. अतः तादृशसम्बन्धः कः? कोऽपि आगत्य गणितविषये ग्रन्थरचनां कर्तुं न शक्नोति, न पारयति. अतः कश्चन पण्डितः स्यात्, विद्वान् स्यात्, सः एव एतत् कार्यं कर्तुं शक्नोति इति कारणात् सम्बन्धः अपि वक्तव्यः. अनन्तरं विषयः, विषयः नाम ग्रन्थे कः विषयः उक्तः. यदि अहम् एकं ग्रन्थं स्वीकरोमि, अहं योगविषये पठितुम् इच्छामि, अतः योगसूत्रम् इति एकं ग्रन्थम् अधिकृत्य पठनस्मि, किन्तु तादृशयोगतारावली इति अन्यग्रन्थः अस्ति, योगतारावलीम् अधिकृत्य अहं पठामि, भवतु तादृश अन्यग्रन्थाः के के योगशास्त्रे सन्ति इति अहम् अन्वेष्टुम् इच्छामि. इदानीं योगरत्नाकरः इति कश्चन ग्रन्थः अस्ति, अहं तं ग्रन्थं स्वीकृत्य अस्तु अहं पठामि इति उपक्रमे. तदानीं मङ्गलश्लोकं पठामि चेत् तत्र ततः एव अवगम्यते योगविषये अस्ति वा अयं ग्रन्थः, अन्यविषये अस्ति वा अयं ग्रन्थः इति. यद् उक्तं मया उदाहरणरूपेण योगरत्नाकरः इति ग्रन्थः, सः ग्रन्थः तु आयुर्वेदग्रन्थः अस्ति. अतः प्रथमश्लोकादेव मया अवगम्यते, अस्तु अस्तु, योगग्रन्थः नास्ति अयं ग्रन्थः, आयुर्वेदग्रन्थः अस्ति, अस्तु इदानीं मम केन्द्रं न भवति, अनन्तरं द्रष्टुं शक्यते इति अहं
पार्श्वे स्थापयामि अनन्तरम् अन्य ग्रन्थं प्रति गच्छामि अतः विषयः कः इति प्रथम मङ्गलश्लोके एव उच्यते चेत् सर्वेषां सौकर्याय भवति तत् इति इदानीं किञ्चित् पूर्वं गन्तुं शक्नोति वा अत्र हा प्रीतिं भक्तजनस्य यः जनयते इति श्लोकं पठितवन्तः वयम् अत्र अनुबन्धचतुष्टयं कथं घटन्ते इति वयं पश्यामः अधिकारिकः इति अधिकारिकः इति प्रायः अत्र स्पष्टतया व्यक्ततया न उक्तम् अतः अनन्तरम् आगच्छामः अग्रे विषयः अस्ति प्रयोजनम् इति अग्रिमपत्रं गच्छतु वदामि प्रयोजनम् इति प्रयोजनं किम् इति चेत् अत्र पूर्वस्मिन् श्लोके किं वदति पाटीं सद्गणितस्य अन्यसद्गणितस्य पाटीं पाटी विषये एव अन्य विशेषणानि सन्ति भवतु अहं वच्मि इति वदति लीलावतीं सद्गणितस्य पाटीं वच्मि इति अन्वयः आगच्छति अतः प्रयोजनं किम् इति चेत् पाटीगणितम् अथवा गणितस्य प्रक्रियां वद प्रक्रियायाः प्रतिपादनम् एव अस्य ग्रन्थस्य प्रयोजनम् अन्यापि वक्तुं शक्यते कथं प्रतिपादनम् अथवा केवलम् अस्तु एतस्मिन् पाटीगणितविषये एव बहवः पूर्वग्रन्थकाराः अपि ग्रन्थान् रचितवन्तः अत्र को विशेषः नाम अत्र पश्यतु लालित्ययुक्ता अस्ति अनन्तरम् एकनिमिषं न अत्रैव भवतु हा लालित्ययुक्ता अस्ति अनन्तरं सुस्पष्टा अस्ति कोमलपदैः निर्दुष्टपदैः लिखिता लीलावती पाटी अथवा अयं ग्रन्थः लिखितः इति वदति कदाचित् दोषाः आसन् पूर्वस्मिन् ग्रन्थे अथवा पूर्वस्मिन् ग्रन्थेषु अनन्तरं कदाचित् कठिनता आसीत् अवगमने क्लेशः आसीत् प्रायः कदाचित् स्पष्टता नासीत् कुत्रचित् तादृशान् दोषान् निवार्य अहं स्पष्टां प्रक्रियाम् अमलपदैः विरचितां प्रक्रियां लीलावतीं प्रक्रियां सद्गणितस्य प्रक्रियाम् अहम् इदानीं वदामि इति प्रयोजनं वदति अग्रे गच्छतु सम्बन्धः तु साक्षात् स्पष्टतया अस्ति एषः गणितज्ञः गणितविद्वान् अस्ति अतः प्रतिपादकसम्बन्धः इति उच्यते प्रतिपादकः सः भास्कराचार्यः प्रतिपाद्यः अयं ग्रन्थः अस्ति प्रतिपाद्यप्रतिपादकसम्बन्धः इति उच्यते अनन्तरम् अन्ते विषयः तु पूर्वमेव उक्तं पाटी इति साक्षात् वदति पाटीं सद्गणितस्य पाटीं वच्मि इति सद्गणितस्य पाटीं पाटी एव ग्रन्थस्य विषयः किन्तु प्रथम अनुबन्धचतुष्टये प्रथम अंशः आगच्छति अधिकारिकः इदानीं कोमलपदैः उच्यते सुस्पष्टतया उच्यते इत्यादि विवरणात् वयं ज्ञातुं पारयामः यत् ये आरम्भस्तरे सन्ति गणितशास्त्रे तादृशजनाः एव अत्र अधिकारिणः इत्युक्ते सर्वे इच्छुकाः जिज्ञासवः एव अत्र अधिकारिणः इति यद्यपि स्पष्टतया नोक्तम् अत्र वयं स्वीकर्तुं शक्नुमः अस्य शैली अपि एवम् अस्ति शैली अपि अग्रे द्रष्टुं शक्यते शैली अपि रमणीया शैली अस्ति सरला शैली अस्ति अतः अतीवकठिनसंस्कृतं नास्ति इति कारणात् ये किञ्चित् संस्कृतं जानन्ति येषाम् इच्छा बहु अस्ति गणितशास्त्रं पठितुं ते सर्वे अपि अधिकारिणः इति सः तत्र विवक्षति अनन्तरम् अग्रे मङ्गलस्य अत्र अन्यविषयः अपि कश्चन विषयः वक्तव्यः मङ्गलश्लोकः अस्ति मङ्गलश्लोकाः सर्वत्र दृश्यन्ते किन्तु मङ्गलश्लोकाः त्रिविधाः इति स्थूलतया भिद्यन्ते कथम् आशीर्नमस्क्रिया वस्तुनिर्देशः इति
आशीः अस्ति इति केचन मङ्गलश्लोकाः, नमस्क्रिया अस्ति इति केचन केचन मङ्गलश्लोकाः, वस्तुनिर्देशः अस्ति इति केचन मङ्गलश्लोकाः, कदाचित् एकस्मिन् मङ्गलश्लोके एव अंशद्वयमपि भवितुम् अर्हति, केवलम् एकः अंशः एव स्यात् इति निर्बन्धः नास्ति. आशीः इति चेत् मङ्गलं भवतु तादृशः श्लोकः आगच्छति चेत् आशीर्मङ्गलश्चरणम् अथवा मङ्गलश्लोकः इति उच्यते. उदाहरणं, भवतु मम परस्मिन् चेमुषी भक्तिरूपा इति रामानुजाचार्यस्य मङ्गलश्लोकः श्रीभाष्यस्य आरम्भे भवति. मम भवतु मम परस्मिन् चेमुषी भक्तिरूपा, चेमुषी भक्तिरूपा मम समीपे भवतु, तद्वत् किमपि प्रार्थनारूपेण करोति अथवा आशीः आशीर्वचनं वदति. आशीर्वचनं वदति चेत् आशीः इति तस्य वर्गः. अनन्तरं नमस्क्रिया, देवस्य नमनं तत्र क्रियते इति चेत् नमस्क्रिया. अत्र अस्माकं श्लोके प्रीतिं भक्तजनस्य योजनयते विघ्नं विनिघ्नन् स्मृतः तम् इति यदुक्तं पूर्वं, तस्मिन् श्लोके तु नमस्क्रिया अस्ति एव, गजाननस्य नमस्कारं करोति सः, अतः नमस्क्रिया अस्ति. वस्तुनिर्देशः इत्युक्ते अग्रे ग्रन्थे किं किं वक्ष्यते इति तत्र प्रतिपादनम् अस्ति चेत् तत्र वस्तुनिर्देशः अस्ति. अस्मिन् मङ्गलश्लोके तु वस्तुनिर्देशः अस्ति एव. पाटीम् अहं वदामि इति सः सूचयति, सद्गणितस्य पाटीं वदामि, प्रक्रियां वदामि इति सूचयति. अतः अयं श्लोकः नमस्क्रिया वस्तुनिर्देश अंशौ अंशयोः प्रतिपादनं करोति, अथवा एतौ अंशौ अत्र स्तः अस्मिन् मङ्गलश्लोके इति वक्तुं शक्यते. अतः आहत्य किम् आशीर्नमस्क्रिया वस्तुनिर्देशः इति त्रिधा मङ्गलश्लोकाः भिद्यन्ते. केवलं त्रिधा न, एतयोर्मध्ये वस्तुद्वयं शक्यते तत्र, अथवा विषयद्वयमपि एकस्मिन् श्लोके भवितुम् अर्हति, अथवा एते त्रयः विषयाः अपि एकस्मिन् श्लोके भवितुम् अर्हन्ति इति तावद् अवगन्तव्यम्. अग्रे गच्छतु. अतः अत्र प्रथमं तावत् मङ्गलश्लोकेन आरम्भं कृतवन्तः अद्य. अधुना अग्रे पारिभाषिकशब्दाः के के इति सः वदति. वयं लेन्त्, ब्रेत्, वेट् इत्यादि वयं वदामः, अतः तयोर् तेषां मध्ये कः सम्बन्धः अस्ति इत्यादि विषये सः कांश्चन श्लोकान् उक्त्वा अनन्तरं साक्षात् ग्रन्थे प्रविशति. किं वक्ष्यति अग्रे इति अग्रिमसत्रे अग्रिमकक्ष्यायां वयं पश्यामः. धन्यवादः. इदानीं प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति. कुत्रापि अस्पष्टता आसीत् अथवा किमपि पुनः वक्तव्यम् अथवा अन्यथा किमपि करणीयम् एवं किमपि अस्ति चेत् वक्तुम् अर्हन्ति, नास्ति चेत् समापयितुं शक्नुमः. पिपिटि प्रेषयति किम्? हा सत्यं, तद् प्रेषयामः. अस्तु. भवतु, तर्हि कोऽपि संशयः इदानीं नास्ति इति भासते. अनन्तरम् अस्ति चेदपि वयं प्रेषयामः पिपिटि सञ्चिकां प्रेषयामः, तद्दृष्ट्वा तत्र संशयः कोऽपि अस्ति चेत् अनन्तरमपि प्रष्टुं शक्नुवन्ति सर्वे. तर्हि अद्य समापयामः कक्ष्यां. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः. एकनिमिषं, संशयः अस्ति वा? अस्तु. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. धन्यवादः पुनर्मिलामः.